अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। दिल्ल्यां द्विदिवसीयस्य आतङ्कवाद निरोधि सम्मेलनस्य आरम्भः अद्य। गृहमन्त्री अमित शाह उक्तवान्, भारतस्य सुरक्षा व्यवस्थायाः दृढतायै अभिकरणेषु परिवर्धेत समन्वयः। वक्फ बोर्ड इत्येतेन सम्बद्धायाः संयुक्तसंसदीय समितेः अध्यक्षः जगदम्बिकापालः अद्य कुर्यात् कर्णाटकप्रवासम्। बीजापुर हुबली इति जनपदयोः वक्फ विरुद्ध्य प्रदर्शनरतान् कृषकान् असौ सम्मिलेत्। स्वरकोकिलायै शारदा सिन्हा इत्येतस्यै अन्तिमश्रद्धाञ्जलिः पटनानगरे राजकीयसम्मानेन सह भवेत्। अद्य तस्याः अन्तिमसंस्कारः। देशवासिषु सूर्यषष्ठिपर्वणः अस्ति उत्साहः। पूजायाः तृतीये दिने अद्य अस्तं गम्यमानाय सूर्याय भवेत् अर्घ्यप्रदानम्। पटनानगरे घट्टेषु अस्ति सर्वविधा व्यवस्था। अथ संयुक्तराज्य अमेरिका देशस्य निर्वाचने कमला हैरिस इत्येतया स्वीकृतः पराजयः। ट्रम्प इत्येतस्मै शुभकामना वचांसि प्रकटितवती असौ लोकतन्त्राय समानन्यायार्थं सर्वथा कार्यं करिष्ये इत्यपि अवोचत् कमला हैरिस इत्येषा। साम्प्रतं वार्ताः विस्तृतीकृताः। केन्द्रीय गृहमंत्री अमित शाह अद्य NIA अर्थात राष्ट्रियान्वेषणाभिकरणद्वारा दिल्ल्याम् आयोज्यमानस्य ऐषमः आतंक निरोधि सम्मेलनस्य उद्घाटनसमारोहं सम्बोधयेत्। एतत् द्विदिनात्मकं सम्मेलनम् अद्य समारभ्य श्वः अर्थात् शुक्रवासरं यावत् प्रचलिष्यति। एतस्मिन् सम्मेलने आतंकवाद निरोध्यन्वेषणे अभियोजनम् आलक्ष्य अनुभवानां प्रथानां च संविभाजनम् आधृत्य अथ च अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु चर्चा भविष्यति। एतेन सम्मेलनायोजनेन देशस्य सुरक्षास्वरूपं सुदृढं भविष्यति अथ विविधानाम् अभिकरणानां मध्ये समन्वयसमेधनमपि जायेत। तावत् आतङ्कनिरोधि सम्मेलनस्य उद्घाटनसमारोहे स्वीये सम्बोधनविषये उत्सुकतां प्रकाशयन् केन्द्रीयः गृहमन्त्री अमित शाहः सामाजिके सञ्जालपटले X इत्यत्र लिखितवान् यत् मोदीप्रशासनं शून्यसहनपरकीयया नीत्या समम् आतङ्कमुक्तभारतस्य निर्माणाय प्रतिबद्धमस्ति। द्विदिवसीयम् आतङ्कवादनिरोधि सम्मेलनम् एतत् भारतस्य सुरक्षास्थितिं दृढयितुम् अभिकरणानां मध्ये समन्वयम् इतोपि समेधिष्यते। सम्मेलने सम्बोधनार्थम् उत्सुकः अस्मि इति। वक्फ बोर्ड इत्येतेन सम्बद्धायाः संयुक्तसंसदीय समितेः अध्यक्षः जगदम्बिकापालः अद्य कर्णाटकप्रवासं कुर्यात्। असौ बीजापुर हुबली जनपदयोः वक्फ इत्येतत् विरुद्ध्य प्रदर्शनं कुर्वतः कृषकान् सम्मिलेत्। वस्तुतः एषः प्रवासः भाजपेति दलसांसदस्य तेजस्वी सूर्या इत्यस्य निवेदनानन्तरं जायमानमस्ति। तेन कृषकाणां समस्याश्रवणपरः विषयः उपस्थापितः आसीत्। तत्रैव जगदम्बिकापाल इत्यस्य प्रवासात् पूर्वमेव कोलाहलः जायमानः अस्ति। विपक्षिणः केचन सांसदाः तदीयेन एकाकिगमनेन रुष्टाः सन्ति। अनेके सांसदाः एतद्विषये परिदेवनां प्रकटितवन्तः यत् निर्णयाः सामूहिकाः एव स्वीक्रियमाणाः न तु वैयक्तिकाः। एतद्विषये तैः सांसदैः तु लोकसभाध्यक्षाय ओम बिर्ला इत्येतस्मै परिदेवना अपि समर्पिता अस्ति। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिनिर्वाचने तत्रत्यस्य रिपब्लिकन पार्टी इत्यस्य प्रत्याशित्वं भजमानः डोनाल्ड ट्रम्प इत्यसौ प्रभावपूर्णं विजयमधिगतवान्। विजयप्राप्तेः पश्चात् डोनाल्ड ट्रम्प इत्यसौ स्वकीये प्रथमे सम्बोधने स्वदेशस्य जनेभ्यः धन्यवादं प्रदाय उदघोषयत् यत् साम्प्रतं संयुक्तराज्य अमेरिका देशाय सुवर्णमयस्य युगस्य स्यात् समारम्भः इति। आप्रवासनविषये तावत् ट्रम्प इत्यसौ सबलं निगदितवान् यत् असौ स्वदेशस्य सीमाक्षेत्राणि विशिष्य पिधानी करिष्यति इति।
डोनाल्ड ट्रम्प इत्येतेन स्वसम्बोधनक्रमे वर्तमानवैश्विकस्थितेः विषये अपि उक्तं। तदीये प्राक्तने कार्यकाले युद्धादिघोरकृत्यानि तथा न जातानि इति तेन विशेषतः स्मारितं। तदनुसारं तु तदीये गते कार्यकाले विपक्षिणः चिन्तितवन्तः यत् तत्कारणात् युद्धं स्यादारब्धं, परं स्थितिः तदा इतः अन्या एव आसीत्। स्वसम्बोधने ट्रम्प इत्येतेन उक्तं यत् ईश्वरः संयुक्तराज्य अमेरिकादेशस्य उद्धाररूपात् विशेषकारणात् तस्य जीवनं रक्षितवान्। एतेन सहैव असौ संयुक्तराज्य अमेरिकादेशस्य समुज्ज्वलभविष्यविषये अपि निगदितवान्। Many people have told me that God spared my life for a reason. And that reason was to save our country and to restore America to greatness. And now we are going to fulfill that mission together. We're going to fulfill that mission. But this is also a massive victory for democracy and for freedom. Together we're going to unlock America's glorious destiny, and we're going to achieve the most incredible future for our people. संयुक्त राज्य अमेरिकीय राष्ट्रपति निर्वाचने डोनाल्ड ट्रम्प इत्येतस्य विजयविषयम् अधिकृत्य प्रधानमन्त्री नरेन्द्र मोदी तम् अभिनन्दितवान्। एक्स इत्याख्यस्य सामाजिकान्तर्जालपटले ट्रम्प इत्येतेन सह स्वकीयानि कानिचन छायाचित्राणि संविभाज्य असौ लिखितवान् यत् मम मित्राय डोनाल्ड ट्रम्प इत्येतस्मै ऐतिहासिकविजयाय हार्दम् अभिनन्दनं। यथा भवान् स्वपूर्वकार्यकाले सफलतायाः नूतनानि शिखराणि स्पृष्टवान्, तद्वदेव अहं भारत-संयुक्तराज्य अमेरिका व्यापिनीं सम्बद्धां वैश्विकीं सामाजिकीं च सहभागिताम् अधिकां दृढां कर्तुम् अस्मदीयसहयोगक्षेत्रं नवीकर्तुं प्रतीक्षे। वयं सम्मिल्य स्वजनहिताय कार्यं कुर्मः, वैश्विकशान्तिं, स्थिरतां, समृद्धिं च प्रवर्धयेम इति। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिपदनिर्वाचने डोनाल्ड ट्रम्प इत्येतस्मात् प्राप्तस्य पराजयस्य पश्चात् डेमोक्रेटिक इति दलस्य प्रत्याशिनी कमला हैरिस इत्येषा स्वीयं पराजयं स्वीकृतवती। सा उक्तवती यत् डोनाल्ड ट्रम्प इत्येतस्मै वर्धापनं। सा हार्वर्ड विश्वविद्यालये निजसमर्थकान् उक्तवती यत् निजादर्शेभ्यः न कदापि पराजयं स्वीकुर्वन्तु इति। ध्येयास्पदमस्ति यत् कमला हैरिस इत्येषा संयुक्तराज्य अमेरिकादेशस्य इतिहासे राष्ट्रपतिपदाय द्वितीया महिला भवितुं प्रत्याशिनी आसीत्। केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः प्रधानमन्त्री विद्यालक्ष्मी योजनायाः केन्द्रीयमन्त्रिमण्डलगतम् अनुमोदनम् आलक्ष्य प्रसन्नतां प्रकटितवान्। एतया हि विशिष्टयोजनया देशस्य मेधाविनः छात्राणां लाभः भविष्यति इत्यपि असौ दृढतया उक्तवान्। ध्यानास्पदमस्ति यत् ह्यः एव प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षे केन्द्रीयमन्त्रिमण्डलस्य ह्यस्तनयोः समुपवेशने बहवः महत्त्वपूर्णाः निर्णयाः जाताः। केन्द्रीयमन्त्री अश्विनी वैष्णवः अवदत् यत् मोदीप्रशासनं सदैव कृषकहिताय प्राधान्यं ददाति, अत एव भारतीयखाद्यनिगमस्य अधिकं सुदृढीकरणं विधीयते इति। कृषकैः सह मन्त्रिमण्डलस्य निर्णयेषु मध्यमवर्गीय युवजनेभ्यः अपि महत्त्वपूर्णयोजनायाः समारम्भार्थं सहमतिः जाता अस्ति। सा हि विशिष्टा नवा च योजना प्रधानमन्त्रिविद्यालक्ष्मी योजना इत्येवं परिकीर्तिता स्यात्। एतया योजनया आर्थिकदृष्ट्या दुर्बलानां परं प्रतिभावतां छात्राणां शिक्षार्जनमार्गे धनस्य अभावः न कथमपि जायेत। चित्रकूटे आयोजिते पंडित राम किंकर जन्म शताब्दी समारोहे राष्ट्रीय स्वयंसेवक संघस्य प्रमुखः डॉक्टर मोहन भागवतः सहभागितां वहितवान्। अत्रान्तरे मोहन भागवतः कथितवान् यत् वर्तमानसमये कतिपयजनाः कामयन्ते यत् भारतं शक्तिहीनं स्यात्, परं सत्यजयः तु निश्चितः एव। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः महाराष्ट्रस्य अमरावत्यां हि जनसभां संबोधितवान्। असौ तत्र पुनरपि संघटितशक्तेः चर्चां विहितवान्। प्रसिद्धायाः लोकगायिकायाः शारदा सिन्हा इत्येतस्याः
पार्थिवं शरीरं ह्यः पटनानगरं प्राप्नोत्। अन्तिमसंस्कारः तावत् तस्याः अद्य भवेत्। तावता शारदा सिन्हा इति तस्याः पार्थिवशरीरं तस्याः आवासे अन्तिमदर्शनाय स्थापितमस्ति। मुख्यमन्त्री नीतीशकुमारः तद्गृहं प्राप्य श्रद्धाञ्जलिं समर्पितवान्। शारदा सिन्हा इति तस्याः पुत्रः अंशुमान् सिन्हा इत्यसौ अपि स्वमातुः निधनं नैजक्षतिं समेत्य कलासंस्कृतिजगते अपि महतीं क्षतिं संसूचितवान्। असौ उक्तवान् यत् जनाः मम मातुः गीतानि सूर्यषष्ठिमहापर्वणः पर्यायभूतानि मन्यन्ते। अथ सूर्यषष्ठिमहापर्वकाले एव असौ पञ्चतां गता इति विशिष्टम्। महाराष्ट्रविधानसभानिर्वाचनाय सप्ताहद्वयमेव अवशिष्टं तत्र कालः अवशिष्टः अस्ति। अत्रान्तरे सकलानि अपि राजनीतिकदलानि जनतासमक्षं प्रतिबद्धताः प्रदर्शयन्तः सन्ति। एतस्मिन् क्रमे अजितपवारस्य एनसीपी इति दलेन अपि गतदिने विधानसभानिर्वाचनम् उद्दिश्य स्वीयं घोषणापत्रं प्रकाशितम्। घोषणापत्रानुगुणम् एनसीपी इति दलेन महिलाभ्यः, युवभ्यः, कृषकेभ्यः अथ वरिष्ठनागरिकेभ्यः अनेकविधाः घोषणाः कृताः सन्ति। राष्ट्रियराजधान्यां दिल्ल्यां समेधमानस्य प्रदूषणस्य दुष्प्रभावः सूर्यषष्ठिपर्वणि अपि दृश्यते। तावत् दिल्ल्यां प्रदूषणकारणेन यमुनानद्याः तटे सूर्यषष्ठिपर्वपूजनं नैव विधास्यते। दिल्ल्युच्चन्यायालयेन प्रदूषणदुष्प्रभावं दृष्ट्वा यमुनानदीतटे पूजार्थम् अनुमतिः नैव प्रदत्ता। ध्येयास्पदमस्ति यत् उच्चन्यायालये पञ्जीकृतायां याचिकायां यमुनानद्यां सूर्यषष्ठिपर्वणः समायोजनस्य अनुमतिः अभियाचितं गता आसीत्। सममेव दिल्ल्युच्चन्यायालयेन कथितं यत् यमुनानद्याः जलं नैव स्वच्छमस्ति। जनाः मलिनं जलम् उपविश्य पूजां करिष्यन्ति चेत् रुग्णाः भविष्यन्ति। वयम् एतस्मात् कारणात् एतदर्थम् अनुमतिं नैव प्रदातुं शक्नुमः इति। लोकास्थायाः महापर्वणः छठ इत्यस्य नाम सूर्यषष्ठ्याः अद्य तृतीयं दिनमस्ति। एतस्मिन् दिने अस्तं गम्यमानाय सूर्याय अर्घ्यं समर्प्यते। अद्य व्रताचारिणः निर्जलं व्रतं सन्धारयन्ति। एतस्मिन् अवसरे जले स्थित्वा सूर्यदेवाय जलार्पणस्य अत्यधिकं महत्त्वं भवति। मान्यतानुसारं सूर्याय अर्घ्यप्रदानेन मानसिकी शान्तिः, सांसारिकी प्रगतिः, समृद्धिः, आशीर्वादः च प्राप्ताः भवन्ति। व्रतम् एतं महिलाः सन्ततेः सुखमयजीवनकामनाम् अथ परिवारस्य सुखसमृद्धिं च सन्धार्य समाचरन्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।